अंदर की नमस्कार भक्ति संगीता स्वागत ना पेर शारदा कामेश्वरी ओ श्रीमात्रे नमः गुरवे नमः महागणाधिपतये नमः विश्वेश्वरविरूपाक्षविश्वरूप सदाशिव शरणं भवभूते स करुणाकरशङ्करहरसिंभो महादेव विश्वे शिवशंकसर्वात्मा नीलकंठ नमोस्त नीलकंठ नमोस्त नीलकंठ कृता शिवानंद लहरी कञ्चित् कालमुमा महेश भवतः पादरविन्दार्चनैः कञ्चिद् ध्यानसमाधिभिश्चनतिभिः कञ्चित् कदा कर्णनैः कञ्चित् कञ्चिदवेक्षणैश्चनुत्भिः कञ्चिद्दशामीदृशे यः प्राप्नोति मुदा त्वदर्पितमना जीवन् समुक्तः खलु बाणत्वं वृषभत्वमर्धवपुष भार्या त्वमार्यापते सखिता मृदङ्गवहता चेत्यादिरूपं दधौ त्वत्पादेनपणौ च कृतवान् त्वद्देहभागो हरिः पूज्यात् पूज्यतरसये व हि न चेत् को वा तदन्योऽधिकः जननं रुद्युतानं सेवया देवतानं न भवति सुखलेशसंसयो नास्तीत त्रहा आजने मम रुदरुपम साम्भमिसो भजन्ते ये हस परम सोख्यम ते हिधन्यालभांते